हविकदायकं पापनाशकं भवसमेरितं यस्य नामकं पवनसोनुना सेवितं सदा दशरथात्मजं रामनाश्रदे निशिचरद्विषं कीर्तिचन्द्रिका शिशिरिदाखिरक्षोणिमण्डलम् अशरणावनप्रीणनावृतं दशरथात्मजम् रामनाश्रये रेघुकुलोत्तमं कौशिकादृतं पितृकृते वृतारण्यजीवितम्

दशरथात्मजं राममाश्रये मुकुटधारिणं वारिजक्षणं श्रवणसञ्चला रत्नकुण्डलम् इलसुमोपमो तुङ्गनासिकं दशरथात्मजं राममाश्रये विशदसुस्मितं वन्यमालिनं सशरकार्मुकोल्भासिदुर्युगं कृषकडीतडं पीतवाससं दशरथात्मजं राममाश्रये अभयदाङ्घ्रकं लक्ष्मणान्वितम् जनकजायुतं मारुतिभुवनप्रियं श्यामसुन्दरम् दशरथात्मजं राममाश्रये सुरमुनीश्वरा ब्रह्मकीर्तितं वरुणसोनुनाचादिवर्णितम् आमितसद्गुणं पुरुषोत्तमं दशरथात्मजं राममाश्रये निहतदुष्कृतं साधुरक्षकम् नियतधार्मिकाजारशिक्षकं निखिलवीष्टपक्षेमकांक्षितं दशरथात्मजम् ये अखविनाशनं यल्कथामृतं सुखविधायकं मुक्तिसाधकम् परमधर्मणाश्चाश्रयं च तं दशरथात्मा